हरि ओम् नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः प्रथमभागस्य 15. दिनं द्वितीयाध्यायस्य प्रथमं श्लोकं पठामः। द्वितीयोऽध्यायः साङ्ख्ययोगः। सञ्जय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तम् इदं वाक्यम् उवाच मधुसूदनः। पदच्छेदं पश्यामः। पदच्छेदः सञ्जयः उवाच तं तथा कृपया आविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तम् इदं वाक्यम् उवाच मधुसूदनः। अत्र पदपरिचयं वयं प्राप्नुमः। अत्र अश्रुपूर्णाकुलेक्षणम् इत्येतद् समस्तपदं वर्तते। तत्र विग्रहः अश्रुभिः पूर्णम् इति अश्रुपूर्णम् इति तृतीया तत्पुरुषसमासः। पुनः एतद् ईक्षणम् एतत्तु नेत्रम् इत्यस्मिन् अर्थे भवति इति कारणेन नेत्रद्वयमस्ति इति कारणेन अश्रुपूर्णे इति द्विवचनं भवितुम् अर्हति। यत्र अश्रुणा पूर्णे इति अश्रुपूर्णे। पुनः अश्रुपूर्णे च आकुलं च इत्युक्ते आकुले च इति अश्रुपूर्णाकुले। अत्र पुनः अश्रुपूर्णाकुले ईक्षणे यस्य सः इति अश्रुपूर्णाकुलेक्षणः। तम् इति अश्रुपूर्णाकुलेक्षणम्। अत्र अश्रुपूर्णे इत्यत्र तृतीया तत्पुरुषसमासः। अश्रुपूर्णे च आकुले च इति कर्मधारयः। पुनः अश्रुपूर्णाकुले ईक्षणे यस्य सः बहुव्रीहिसमासः। तम् इति द्वितीयाविभक्तिः। अत्र अर्थः कः? अश्रुणा पूर्णे नेत्रे तथा आकुले नेत्रे यस्य सः तम् इति अर्थः. So one which is the eyes which are filled with tears and eyes which are disturbed or agitated, anxious is akule. Akulam nam, it is anxious or agitated, it's reddish or whatever you call, right? So which actually expresses the sadness of Arjuna. So Ashrupurnakule Kshanam Nama, it's one who has Ashrupurnakula Ikshanam. Is called Ashrupurnakule Kshanah. Punaha Vishidantam Shatrupratyantarupam. Yaha Vishidati Saha Vishidan Tam iti Vishidantam Ditya Ekavachanantam Rupam. अनन्तरं तावदेव अत्र पदपरिचयः. अत्र अन्वयं पश्यामश्चेत् वस्तुतः तत्र एकमेव वाक्यं वर्तते. अत्र उवाच इति क्रियापदं लिट्लकारस्य रूपं. कः उवाच? मधुसूदनः उवाच. मधुसूदनः किम् उवाच? इदं वाक्यम् उवाच. Madhusudana told this sentence. Kasmai uvacha अथवा kam uvacha अथवा kam prati uvacha. तत्र अर्जुनं प्रति उवाच. अत्र अर्जुनस्य विशेषणानि इमानि भवन्ति. अत्र अश्रुपूर्णाकुलेक्षणम् अर्जुनं प्रति, विषीदन्तम् अर्जुनं प्रति, तम् अर्जुनं प्रति इदं वाक्यम् उवाच. So Arjuna, who is very sad and whose eyes are filled with tears, with him the Madhusudana told this sentence or this statement.
पुनः अत्र एतद् अत्र विद्यते कृपया आविष्टं पुनः कृपया आविष्टम् अर्जुनं प्रति इदं वाक्यम् उवाच मधुसूदनः पुनः कृपया दयया आविष्टम् आच्छादितः one who is covered with or one who has who is filled with kripa. So avishta nama one who is filled with kripa. So with whom the Madhusudana told this sentence. So tatha artha bhavati. पुनः तत्र तथा इति शब्देन एवं रीत्या इत्यपि भवति परन्तु अत्र तदा इत्यस्मिन् अर्थे अपि तथा शब्दः भवति अत्र यथा तथा इत्यस्मिन् अर्थे न दृश्यते अत्र तदा इत्यस्मिन् अर्थे अत्र तथा शब्दः प्रयुक्तः इति केचन अत्र अधः व्याख्यानेषु दृश्यते अतः मधुसूदनः तदा कृपयाविष्टम् अर्जुनं प्रति अश्रुपूर्णाकुलेक्षणम् अर्जुनं प्रति विषीदन्तम् अर्जुनं प्रति तम् अर्जुनं प्रति इदं वाक्यम् उवाच अत्र किं वाक्यम् उवाच अग्रिमश्लोके यदुच्यते तद् मधुसूदनः उक्तवान् इति अर्थः अत्र मधुसूदनः कृष्णः इति अर्थः तत्र पुनः अत्र सञ्जय उवाच इति वर्तते एतद् पुनः पूर्वतनश्लोकं पश्यामः चेत् तत्र प्रथमाध्यायस्य अन्तिमश्लोकं पश्यामः चेत् तत्रापि सञ्जय उवाच इत्येव भवति अत्र अन्तिमश्लोकः अपि सञ्जयेन उच्यते सञ्जय उवाच एवम् उक्त्वा अर्जुनः सङ्ख्ये रथोपस्थ उपाविशत् इति तत्रापि सञ्जय उवाच तद् अग्रिमश्लोकः अयम् अस्ति अत्रापि किमर्थं पुनः सञ्जय उवाच इति अस्ति इति प्रश्नः क्रियते चेत् वस्तुतः अत्र द्वितीय अध्यायस्य अथवा पृथक् भिन्न अध्यायस्य आरम्भत्वात् तत्र अयं श्लोकः केन उच्यते इति ज्ञापयितुम् अत्र व्यासेन तत्र सञ्जय उवाच इति योजितम् इति केचन अधः अवगम्यते इति मन्ये सो यद्यपि अत्र सञ्जय उवाच इति न उक्तं तथापि पूर्वतनश्लोकात् एव अवगम्यते एतदपि सञ्जयेन उच्यते इति परन्तु पुनः एतत् किमर्थम् उक्तं पृथक् सञ्जयः उवाच इति तत्र कारणं तु अत्र पृथक् अध्यायः अयम् अत्र अध्यायस्य आरम्भश्लोकः अयम् अतः अयं श्लोकः अथवा अस्मिन् श्लोके उक्तं विषयं कः उक्तवान् इति पृच्छामः तदानीं तत् स्पष्ट्यार्थम् अत्र सञ्जय उवाच इति वाक्यम् अत्र दृश्यते इति विशेषः that's all for today. Thank you all for watching this video online. If you have any comments or feedback, you can post them in the comment section below. So there is a specific feedback form for this course. I strongly recommend you fill up that feedback form so I can get right feedback. You can also suggest any change needed in the feedback. And thank you all for watching this video online. Let us meet in the next session. Dhanyavadaha.